दशमस्कन्धः अथ 24 42nd chapter. श्रीशुक उवाच व्रजन् राजपथेन माधवः गृहीत अंगविलेप भाजना विलोक्य कुब्जां युवतीं वराननाम् प्रक्षयान्तीं प्रहसन् रसप्रदः त्वं वरोर्वेददुहानुलेपनम् त्यागने वा कथयस्व साधुनः एत्यावयोरङ्गविलेपमुत्तमम् यस्ततस्तेन चिरात् भविष्यति उवाच वाक्यस्यहं सुन्दरकंससम्मता नामायनुलेपकर्मणि बद्धावितं भोजपतेरतिः प्रियम् विनायुवां कोऽन्यतमस्तदर्हति रूपवेशलमाधुर्य भक्तितात्मा ददौ सान्द्रम् उभयोः अनुलेपनम् ततस्तौ अङ्गरागेण स्ववर्ण इतरशोभिना प्राप्त परभागेन
सम्प्राप्तवरभागेन सम्प्राप्तवरभागेन सुभातेनुरञ्जितौ भादेनुरञ्जितो सुषुभादेनुरञ्जितो तस्थौ अङ्गरागेण सवर्णहितरचोभिना सम्प्राप्तवरभागेन सुषुभादेनुरञ्जितो ो भगवान् कुब्जा भगवान् कुब्जा प्रसन्नो भगवान् कुब्जा रुचिराननाम् त्रिवक्त्रां कर्तुम् मनश्चक्रे श्रीं कर्तुं मनश्चक्रे ऋद्रीं कर्तुं मनश्चक्रे स्वयं दर्शने फलम् दर्शयन् दर्शने फलम् प्रसन्नो भगवान् कुब्जा त्रिवक्त्रां रुचिराननाम् ऋद्रीं कर्तुं मनश्चक्रे दर्शयन् दर्शने फलम् भ्याम् आक्रम्य प्रपदे पद्भ्यामाक्रम्य प्रपदे युक्तानपाणिना गयमुल्युक्तानपाणिना प्रवृत्य चुबुके ध्यात्मम् उदनीनमदच्युतः पद्भ्यामाक्रम्य प्रपदे गयमुल्युक्तानपाणिना प्रवृत्य चुबुके ध्यात्मम् उदनीनमदच्युतः अर्जुसमानाङ्गी श्रोणिपयोधरा स्पर्शनात् सद्यः बभूव प्रमदोत्तमा सातद्भर्तुसमानाङ्गी बृहच्छोनिपयोधरा मुकुन्दस्पर्शनात् सद्यः बभूव प्रमदोत्तमा रूपगुणौदार्य सम्पन्ना प्राह केशवम् उत्तरीयान्तमाकृष्य स्मरन्ती जातहृच्छया सम्पन्ना प्राकेशवम् उत्तरीयान्तमाकृष्य स्मयन्ती जातहृच्छया वीरगृहं यामः वीरगृहं यामः त्यक्तुमिह उत्सहे त्वया उन्मतितचित्तायाः प्रसीदपुरुषर्षभ प्रियायाच्यमानः एवं स्त्रियायाच्यमानः रामस्य पश्यतः कृष्णो रामस्य पश्यतः वीक्ष्यानुगानांश प्रशंसाम् उवाचः एवं स्त्रिया याच्यमानः
कृष्णो रामस्य पश्यतः मुखं वीक्ष्यानुगारां च रहसंस्ताम् उवाचः एष्यामि ते गृहं सुभ्रूः एष्यामि ते गृहं शुभ्रोः एष्यामि ते गृहं शुभ्रोः पुंसाम् अधिविकर्षणम् पुंसामधिविकर्षणम् साधिकार्तो गृहाणां नः साधिकार्थो गृहाणां नः साधिकार्थो गृहाणां नः पन्थानां त्वं परायणम् पार्थानां त्वम्परायणम् पार्थानां त्वम्परायणम् एष्यामि ते गृहं शुभ्रोः पुंसामधिविकर्षणम् साधिकार्थो गृहाणां नः पार्थानां त्वम्परायणम् विद्यमाध्यावान्यातम् वृद्धमाध्यामान्याताम् यजन्मार्गे वणिक्पथैः मार्गेव निपथैः प्रजन्मार्गेव निपथैः नानोपायनताम्बूल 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 सुगन्धैः साग्रजोर्चितः गन्धैः साग्रजोर्चितः सद्गन्धैः साग्रजोर्चितः विसृज्यमाध्यावान्याताम् प्रजन्मार्गेव निपथैः नानोपायनताम्बूल सद्गन्धैः साग्रजोर्चितः तद्दर्शनस्मरक्षोभात् दर्शनस्मरक्षोभात् तद्दर्शनस्मरक्षोभात् आत्मानं न अविदन् स्त्रियः आत्मानं न अविदन् स्त्रियः आत्मानं न अविदन् स्त्रियः विस्मृतवासः कबर विस्रस्तवासः कबर विस्रस्तवासः कबर लयालेख्यमूर्तयः मलयालेख्यमूर्तयः मलयालेख्यमूर्तयः तद्धर्शनस्मरक्षोभात् आत्मानं न अविदन् स्त्रियः विस्रस्तवासः कबर मलयालेख्यमूर्तयः पुरान् पृच्छमानः पौरान् पृच्छमानः ततः पौरान् पृच्छमानः स्थानमच्युतः धनुजस्थानमच्युतः धनुजस्थानमच्युतः तस्मिन् प्रविष्टो ददृशे अस्मिन् प्रविष्टो ददृशे तस्मिन् प्रविष्टो ददृशे धनुरेन्द्रमिवाद्भुतम् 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 ततः पौरान् पृच्छमानः धनुजस्थानमच्युतः तस्मिन् प्रविष्टो ददृशे धनुरेन्द्रमिवाद्भुतम् बहुभिर्गुप्तम् पुरुषैर्बहुभिर्गुप्तम् पुरुषैर्बहुभिर्गुप्तम् निश्चितं परमर्धिमत् अर्चितं परमर्थिमद अर्चितं परमर्थिमद आर्यमानो नृभिकृष्णः आर्यमाणो नृभिर्कृष्णः आर्यमाणो नृभिर्कृष्णः सत्य धनुराददे प्रसस्य धनुराददे पुरुषैर्बहुभिर्गुप्तम् अर्चितं परमर्थिमद आर्यमाणो नृभिर्कृष्णः प्रसस्य धनुराददे वामेन सलीलमुद्धृतम् वामेन सलीलमुद्धृतम् परेण वामेन सलीलमुद्धृतम् सद्यं च कृत्वा निमिषेण पश्यता सत्यं च कृत्वा निमिषेण पश्यताम् सत्यं च कृत्वा निमिषेण पश्यताम् विकृष्य प्रबभञ्ज मध्यतो विकृष्यस्य प्रभञ्च
प्रभञ्जमध्यतो नृणां विदृश्य प्रभञ्जमध्यतो दण्डं मदकर्युरुक्रमः यथेक्षुदण्डं मदकर्युरुक्रमः यथेक्षुदण्डं मदकर्युरुक्रमः करेण वामेन सलीलमुद्धृतम् सत्यं ददत्तानिमिषेण पश्यताम् नृणां विदृश्य प्रभञ्जमध्यतो यथेक्षुदण्डं मदकर्युरुक्रमः भज्यमानस्य धनुषो भज्यमानस्य दखं रोदसी दिशः दग्धं रोदसी दिशः शब्दर्थं रोदसी दिशः पूरयामासयं श्रुत्वा पूरयामासयं श्रुत्वा महात्रासमुपागमत् सहात्रासमुपागमत कंसहात्रासमुपागमत धनुषा भज्यमानस्य शब्दस्थं रोदसी दिशः पूरयामासयं श्रुत्वा कंसहात्रासमुपागमत दक्षिणः सानुचराः तद्रक्षिणः सानुचराः पिता आततायिनः कुपिता आततायिनः गृहीतु कामा आवभ्रुः गृहीतकामा आवभ्रुः गृह्यता मध्यतामिति मध्यतामिति तद्रक्षिणः सानुचराः कुपिता आततायिनः गृहीतु कामा आवभ्रुः गृह्यतां बध्यतामिति दुरभिप्रायान् विलोक्य बलकेशवौ विलोक्यबलकेशवो क्रुद्धौ धन्वन आदाय क्रुद्धो धन्वनादाय बलेतांश्च जग्नतुः एतां च जग्नतुः अक्षतान् दुरभिप्रायान् विलोक्यबलकेशवो क्रुद्धो धन्वन आदाय फलेतां च जग्नतुः नमः हरे नमः